जय श्री कृष्ण, जय सिया राम, जय माता दी, ओम नमः शिवाय। आज आप सभी के समक्ष मैं आध्यात्म रामायण के अंतर्गत वर्णित उमा और महेश्वर के संवाद का बीच का श्री राम गीता का प्रसंग लेकर के, स्तोत्र मंत्र का प्रार्थना लेकर के, स्तुति वंदना का प्रार्थना लेकर के उपस्थित हुआ हूँ। अति ही दिव्य, अति ही प्रसिद्ध ये राम गीता श्रवण करते हुए अपने जीवन को धन्य बनाए और इसको श्रव्य दृश्य के माध्यम से आप तक पहुंचा रहा हूँ। आइए इस दिव्य राम गीता का श्रवण करते हुए हम सभी लाभान्वित बने। श्री महादेव उवाच। ततो जगन्मङ्गलमङ्गलात्मना विधाय रामायण कीर्तिमुत्तमां चचार पूर्वाचरितं रघुत्तमो राजर्षिवर्यैः अभिसेवितं यथा। सौमित्रिणा पृष्ट उदार बुद्धिना रामः कथा प्राह पुरातनी शुभा। राज्ञा प्रमातस्य नृगस्य शापतो द्विजस्य तिर्यक्त्वमथाह राघव। कदाचिदेकान्त उपस्थितं प्रभुं रामं रमालालितपादपङ्कजम् सौमित्रिरासादितशुद्धभावना प्रणम्य भक्ता विनयान्वितो ब्रवीत्। त्वं शुद्धबोधोषि हि सर्वदेहिना आत्मा स्यधीशोषि निराकृते स्वयं प्रतीयसे ज्ञानदृशां महामते पादाब्जभृङ्गाहितसङ्गसङ्गिनाम्। अहं प्रपन्नोऽस्मि पदाम्बुजं प्रभो भवापवर्गं तव योगि भावितम्। यथाञ्जसा ज्ञानापारवारिधिं सुखं तरिष्यामि तथानुसाधि माम्। श्रुत्वाथ सौमित्रवचोऽखिलं तदा प्राह प्रपन्नार्तिहर प्रसन्नदी। विज्ञानाज्ञानतमः प्रशान्तये श्रुति प्रपन्नं क्षितिपालभूषणम्। श्रीरामचन्द्र उवाच। आदौ स्ववर्णाश्रमवर्णिता क्रिया कृत्वा समासादितशुद्धमानस। समाप्य तत्पूर्वोपात्तसाधना समाश्रयेत् सद्गुरु आत्मलब्धये। क्रिया श्रीरोदद भवहेतुरादृता प्रिया प्रियौ तौ भवत सुरागिणाम्। धर्मेतरौ तत्र पुनः शरीरकं पुनः क्रिया चक्रवदीयते भवम्। अज्ञानमेवास्य हि मूलकारणं तद्ध्यानमेवात्र विधौ विधीयते। विद्यैव तन्नाशविधौ पटीयसि न कर्म तज्जं सविरोधमीरितुम्। नाज्ञानहानिर्न च रागसंशयो भवेत् तथा कर्म सदोषमुद्भवेत्। ततः पुनः संसृति अप्यवारिता तस्माद् बुधो ज्ञान विचारवान् भवेत्। ननु क्रियाभेदमुखेन चोदिता तथैव विद्या पुरुषार्थ साधनम्। कर्तव्यता प्राणवृता प्रचोदिता विद्या सहायत्वमुपैति सा पुनः। कर्मा कृतौ दोषमपि श्रुतिर्जगो तस्मात् सदा कार्यमिदं मुमुक्षुणा। ननु स्वतन्त्रा ध्रुवकार्यकारिणी विद्या न किञ्चित् मनसाप्यपेक्षते। न सत्यकार्योऽपि हि यद्वदध्वर प्रकाङ्क्षतेऽन्यानपि कारकादिकान्। तथैव विद्या विदिता प्रकाशितैर्विशिष्यते कर्मभिरेव मुक्तये। केचित् वदन्तीति वितर्कवादिनास्तदप्यसदृष्टविरोधकारणात्। देहाभिमानाभिवर्धते क्रिया विद्यागताहङ्कृततः प्रसिद्ध्यते। विशुद्ध विज्ञान विरोचनाञ्चिता विद्यात्मवृत्तिर्चरमेति भण्यते। उदेति कर्माखिल कारकादिभिर्निर्हन्ति विद्याखिल कारकादिकम्। तस्मात् त्यजेत कार्याशेषतः सुधि विद्याविरोधान्न समुच्चयो भवेत्। आत्मानुसन्धानपरायण सदा निवृत्त सर्वेन्द्रियवृत्तिगोचर। याव शरीरादिषु माय आत्मदीस्तावद् विधेयो विधिवादकर्मणाम्। नीतीति वाक्यैरखिलं निषिध्य तत् ज्ञात्वा परात्मानथ त्यजेत क्रियाम्। यदा परात्मात्मविभेदभेदकं विज्ञानात्मन्यवभाति भास्वरम् तदैव माया प्रबलीयतेऽञ्जसा सकारका कारण आत्मसंसृते। श्रुतिप्रमाणाभिविनाशिता च सा कथं भविष्यत्यपि कार्यकारिणी। विज्ञानमात्रादबला द्वितीयता तस्मादविद्या न पुनर्भविष्यति। यदि स्म नष्टा न पुनः प्रसूयते कर्ताहमस्येति मति कथं भवेत्। तस्मात् स्वतन्त्रा न किमप्यक्षेते विद्या विमोक्षाय विभाति केवला। सातैत्तिरीया श्रुतिराह सादरं न्यासं प्रशस्ताखिलकर्मणा स्फुटम्। एतावदित्याह च वाजिनां श्रुतिर्ज्ञानं विमोक्षाय न कर्म साधनम्। विद्यासमत्वेन तु दर्शितास्त्वया क्रतुर्न दृष्टान्त उदारिता समा। फलैः पृथक् बाहुकारकैः क्रतो संसाध्यते ज्ञानमतो विपर्ययम्। सम्प्रत्यवायोः अहमित्यनात्मधीरज्ञः प्रसिद्धा न तु तत्त्वदर्शिना। तस्माद्बुधैस्त्याज्यमभिक्रियात्मभिर्विधानतः कर्म विधि प्रकाशितम्। श्रद्धान्वितस्तत्त्वमसीति वाक्यतो गुरोः प्रसादादपि शुद्धमानस। विज्ञाय चैकात्ममथात्मजीवयो सुखी भवेन्मेरुरिवा प्रकम्पनाम्। आदौ पदार्थावगहरे गतिर्हि कारणम् वाक्यार्थविज्ञानविदो विधानत। त्वत्वं पदार्थो परमात्मजीवकावशीति चैकात्मथ नयोर्भवेत्। प्रत्यकपरोक्षादिविरोधमात्मनोर्विहाय सङ्गृह्यतयोस्सिदात्मताम्। संशोधिता लक्षणया च लक्षितां ज्ञात्वा समात्मानाथाद्वयो भवेत्। एकात्मकत्वा जहति न सम्भवे तथा जहल्लक्षणता विरोधत। सोऽयं पदार्थाविभागलक्षणा युज्येत तत्त्वम् अपदयोरदोषतः। रसादिपञ्चीकृतभूतसम्भवं भोगालयं दुःखसुखादिकर्मणाम्। शरीराद्यन्तवदादिकर्मजं मायामयं स्थूल उपाधि आत्मना। सूक्ष्मं मनोबुद्धि दशेन्द्रियैर्युतं प्राणैरपञ्चीकृतभूतसम्भवम्। भोक्तुः सुखादिरनुसाधनं भवेत् शरीरमन्यद् विदुरात्मनो बुधा। अनाद्यनिर्वाच्यमपीह कारणं माया प्रधानं तु परं शरीरकम्। उपाधिभेदात्तु यत पृथक् स्थितं स्वात्मानात्मन्यवधारयेत् क्रमात्। कोशे स्वयं तेषु तत्तदाकृते विभाति सङ्गात् स्फटिकोपलो यथा। असङ्गरूपोऽयमजो यतो द्वयो विज्ञायतेऽस्मिन् परितो विचारिते। बुद्धेस्त्रिधा वृत्तिरपीह दृश्यते स्वप्नादिभेदेन गुणत्रयात्मना। अन्योन्यतोऽस्मिन् व्यभिचारितो मृषा नित्ये परे ब्रह्मणि केवले शिवे। देहेन्द्रिया प्राणमनस्थिदात्मनां सङ्गादजस्रं परिवर्तते धिया। वृत्तिस्तमो मूलतयाज्ञलक्षणा यावद् भवेत् तावदसो भवोद्भव। नीति प्रमाणेन निराकृतोऽखिलो हृदा समास्वादित सिद्धदानामृत त्यजेदशीसं जगदात्तसदृशं पीत्वा यथाम्ब प्रजहाति तत्फलम्। कदाचिदात्मानमृतो न जायते न क्षीयते नापि विवर्धते न वा। निरस्त सर्वातिशय सुखात्मक स्वयं प्रभः सर्वगतोऽयमद्वय। एवं विदे ज्ञानमये सुखात्मके कथं भवो दुःखमय प्रतीयते। अज्ञानतो ध्यासवशात् प्रकाशते ज्ञाने विलीयेत विरोधत क्षणात्। यदन्यत्र विभाव्यते भ्रमाध्यासामित्याहुरमुविपश्चित। असर्पभूते हि विभावनं यथा रज्ज्वादिके तद् वदतीपीश्वरे जगत्। विकल्पमायारहिते चिदात्मके अहङ्कार एष प्रथमा प्रकल्पित। अध्यास एवात्मनि सर्वकारणे निरामये ब्रह्मणि केवले परे। इच्छादिरागादिसुखादिधार्मिका सदा धिया संसृतिहेतव परे। यस्मात् प्रसोप्तो तदभावत परसुखस्वरूपेण विभाव्यते हिना। अनाद्य विद्युद्भव बुद्धिबिम्बितो जीवः प्रकाशोऽयमिति ह्रियते चित्। आत्मा धिया साक्षितया पृथक् स्थितो बुद्ध्या परिच्छिन्न परशैव हि। चिद्बिम्ब साक्षात्मधिया प्रसङ्गतस्त्वेकत्र वासादनलाक्तलोहवत्। अन्योन्यमध्यासवशात् प्रतीयते जडा जडत्वं च चिदात्मचेतसो। गुरो सकाशादपि वेदवाक्यत सञ्जात विद्यानुभवो निरीक्षतम्। स्वात्मानात्मास्थौपाधिवर्जितं त्यजेदशेषं जडात्मगोचरम्। प्रकाशरूपोऽहमजोऽहमद्वयो सकृद् विभातोऽहमिमतीव निर्मला। विशुद्ध विज्ञान घनो निरामय सम्पूर्णानन्दमयोऽहमक्रिया। सदैव मुक्तोह अचिन्त्य शक्तिमायतिन्नतीन्द्रियः ज्ञानमविक्रियात्मक। अनन्तपारोऽहमहर्निशम्बुधैर्विभावितोऽहं हृदि वेदवादिभिः। एवं सदात्मान अखण्डितात्मना विचारमाणस्य विशुद्धभावम्। अन्यादविद्याः चिरेण कारकैरसायनं यद् उपासितं रुजाम्। विभक्त आसीन उपारतेन्द्रियो विनिर्जितात्मा विमलान्तराशया। विभावयेद एक अनन्य साधनो विज्ञानदृक्केवलात्मसंस्थिता। विश्वं यदेतत् परमात्मदर्शनं विलापयेदात्मनि सर्वकारणे। पूर्णाचिदानन्दमयोऽवतिष्ठते न वेदबाह्यं न च किञ्चिदान्तरम्। पूर्वं समाधिरखिलं विचिन्तये ओङ्कारमात्रं सचराचरं जगत्। तदेव वाच्यं प्रणवो हि वाचको विभाव्यते ज्ञानवशान्न बोधत। अकारसंज्ञं पुरुषो हि विश्वको कारकस्तैजसैर्यते क्रमात्। प्राज्ञोमकार परिपठ्यतेऽखिले समाधिपूर्वं न तु तत्त्वतो भवेत्। विश्वं त्वकारं पुरुषं विलापये उकारमध्ये बहुधा व्यवस्थितम्। ततो मकारे प्रविलाप्य तैजसं द्वितीयवर्णं प्रणवस्य चान्तिमे। मकारमप्यात्मनि चिद्दने परे विलापयेत प्राज्ञमपीह कारणम्। सोऽहं परं ब्रह्म सदा विमुक्तिमं विज्ञानदृङ्मुक्त उपाधितोमलम्। एवं सदा जात परात्म भावना स्वनन्दतुष्ट परिविस्मृताखिल आस्ते स नित्यात्मसुख प्रकाशक साक्षाद् विमुक्तो चलवारि सिन्धुवत्। एवं सदाभ्यस्त समाधियोगिनो निवृत्त सर्वेन्द्रिय गोचरस्य हि विनिर्जिताशेष रिपोरहं सदा दृश्यो भवेयं जितषड्गुणात्मना। ध्यात्वैव आत्मानाहर्निशं मुनितिष्ठेत सदा मुक्त समस्तबन्धना। प्रारब्धस्नानाभिमानवर्जितो मय्यैव साक्षात् प्रविलीयते ततः। आदौ च मध्ये च तथैव चान्ततो भवं विदित्वा भयशोककारणम्। हित्वा समस्तं विधिवादचोदितो भजेत स्वमात्मानथाखिलात्मनाम्। आत्मान्यभेदेन विभावयन्निदं भवत्यभेदेन मयात्मना तदा। यथा जलं वारिनिधौ यथापय क्षीरे वियद व्योम्ननिले यथानिलम्। इत्थं यदीक्षेत हि लोकसंस्थितो जगन्मृषैवैति विभावयन्मुनि। निराकृता श्रुतियुक्तिमानतो यथेन्दुभेदो दिशि दिग्भ्रमादय। यावन्न पश्येदखिलं मदात्मकं तावन्मदाराधन तत्परो भवेत्। श्रद्धालुरत्युर्जितभक्तिलक्षणो यतः यस्तस्य दृश्योऽहमहर्निशं हृदि। रहस्यमेतश्रुतिसारसङ्ग्रहं मया विनिश्चिन्त्य तपोदितं प्रिया। यस्ते तदालोचयतीह बुद्धिमान् समोच्यते पातकराशिवीक्षणात्। भ्रातर्यदीदं परिदृश्यते जगत् मायैव सर्वं परिहृत्य चेतसाम्। मदभावना भावित शुद्धमानस सुखी भवानन्दमयो निरामय। यसेवते माम गुणं गुणात्परं हृदा कदा वा हृदि वा यदि वा गुणात्मकम्। सोऽहं स्वपादाञ्चितरेणुभिस्पृशन् पुनाति लोकत्रितयं यथा रवि। विज्ञानमेतदखिलं श्रुतिसारमेकं वेदान्तवेदचरणेन मयैव गीतम्। यश्रद्धया परिपठेद् गुरुभक्तियुक्तो मद्रूपमेति यदि मद्वचनेषु भक्तिः। मद्रूपमेति यदि मद्वचनेषु भक्तिः। ओम जय जय श्रीमद् आध्यात्म रामायणे उमामहेश्वर संवादे उत्तरकांडे पंचम सर्गः। ओम श्री रामचंद्र अर्पणमस्तु।